श्रीगुरुभ्यो नमः। हरिः ॐ। य इमा विश्वा भुवनानि जुह्वदृशिर्होतानि शसादापितानः स आशिषा द्रविणमिच्छमानः परमच्छदो वर आविवेश। विश्वकर्मा मनसा यद्विहाय धाता विधाता परमोत सन्दृक्। तेषामिष्टानि समिषा वदन्ति यत्र सप्तर्षीन् पर एकमाहुः। यो नः पिता जनिता यो विधाता यो नः सतो अभ्यासज्रजान। यो देवानां नामधा एक एव तगुं सम्प्रश्नं भुवनायन्त्यन्या। तायजन्त द्रविणगुं समस्मा ऋषयः पूर्वे जरितारो न भूना। असूर्ता रजसो विमाने ये भूतानि समकृण्वन्विमानि। न तं विदाथय इदं जजानान्यद्युष्माकमन्तरं भवादि। निहारेण प्रावृता जल्या च सुतृपबुद्धशासश्चरन्ति। परो दिवा पर येना पृथिव्या परो देवेभिरसुरैर्गुहायत्। कग्स्विद्गर्भं प्रथमं दध्रापो यत्र देवाः समगच्छन्त विश्वे। तमिद्गर्भं प्रथमं दध्रापो यत्र देवाः समगच्छन्त विश्वे। अजस्य नाभावध्येकमर्पितं यस्मिन्निदं विश्वं भुवनमधिश्रितम्। विश्वकर्मा यजनिष्टदेव आदित्यगन्धर्वो अभवद्वितीयः।